व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभिः प्लावयन्मां आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। हैवर्ट् इति माहेश्वरसूत्रस्य व्याख्यानं चलति। अत्र विचारः भवति यत् अन्तस्थानाम् अणसु उपदेशः क्रियते तत् किमर्थम्? अन्तस्थानाम् अर्थात् यावाराल। यद्यपि लकारः लण् इति सूत्रे पठितः वर्तते, अयं प्रश्नः लण् इति सूत्रे करणीयः भवेत्, तेन लकारस्यापि तत्र ग्रहणं स्यात्। अण्त्वेन अर्थात् यत्र लण् घटकायः णकारः परणकारः तस्मात् तत्र प्रत्याहारः क्रियते। लण् सूत्रेपि तादृशः एव कश्चन विचारः समागतः, तत्रैव अयं प्रश्नः करणीयः आसीत्। अत्र भगवान् भाष्यकारः अयं प्रश्नः कथम् उत्थापितः इत्यपि काचन जिज्ञासा भवितुमर्हति। एतस्याः जिज्ञासायाः किं समाधानं भवितुमर्हति इति तावत् विचारणीयः विषयः। तस्य कारणम् एवं वर्तते यत् अन्तस्थानां भूयसी स्थिति हैवर्ट् इति सूत्रे वर्तते। अत एव हैवर्ट् सूत्रे एव तादृशः विचारः भगवता भाष्यकारेण अत्र कृतः वर्तते। यतोहि तत्र पूर्वणकारेण अणप्रत्याहारः सर्वत्र गृहीतः भवति, अणदिस् सूत्रं विहाय। तो अणदिस् सूत्रेपि सूत्रस्यापि विचारः तावत् तत्रापि अच् इत्येव भवति, अजुत्सवर्णस्य चा प्रत्ययः इत्येव स्यात्। अणदिस्सवर्णस्य चा प्रत्ययः इति कथनस्य का आवश्यकता? यद्यपि इण् प्रत्याहारे तस्य ग्रहणार्थम् आवश्यकम्, इण् प्रत्याहारे अन्तस्थानां ग्रहणात् तत्र गीर्षु इत्यत्र इण्तेन रेफस्य ग्रहणात् अत्र सुपासकारस्य आदेशप्रत्यययोः इति सूत्रेण अत्र मूर्धन्यषकारः भवति। अतः इण् ग्रहणे तावत् अन्तस्थानाम् उपयोगिता वर्तते, किन्तु अत्र अणदिस्सवर्णस्य प्रत्ययः इति सूत्रे अणग्रहणविषये एतस्य आवश्यकता नास्ति इति मत्वा अत्र प्रश्नः वर्तते, अथ किमर्थम् अन्तस्थानाम् अणसूपदेशः? अत्र समाधानं वदति भगवान् भाष्यकारः, इह संयन्ता संवत्सरः यन्लोकं तल्लोकम् इति परसवर्णस्य असिद्धत्वानुस्वारस्य दुर्वचनं तत्र परस्य परसवर्णे कृते तस्य य ग्रहणेन ग्रहणात् पूर्वस्यापि परसवर्णो यथा स्यात्। अत्र यदा परिणकारेण
अण् प्रत्याहारः गृह्यते तदा अण्त्वेन यकार वकार लकाराणां ग्रहणं भवति। यकार वकार लकाराश्च द्विविधाः वर्तन्ते। यथा पूर्वं सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्याम् उक्तं वर्तते, अनुनासिका ननुनासिक भेदेन यवला द्विधाः, अनुनासिकास्ते द्वयोर्द्वयोः संज्ञा। तो अनुनासिकाः यावाला द्वयोर्द्वयोः संज्ञा भवन्ति। तेन अनुनासिकाः यः यकारः वकारः लकारः सः अनुनासिकस्य यकारस्य वकारस्य लकारस्य अनुनासिकस्य च अनुनासिकस्य यकारस्य वकारस्य लकारस्य संज्ञा भवति। तेन यवल इत्यनेन द्वयोः ग्रहणं भवति तत्र अनुनासिकानुनासिकयोः। अतः यत्र परसवर्णः भवति, यथा संपूर्वक यम धातुः त्रिच प्रत्यय कृते सति अत्र मकारस्य अनुस्वारे अनुस्वारस्य यही परसवर्ण इति परसवर्णस्य प्राप्तिः। यह प्रत्याहारेण यकारस्य ग्रहणात् तस्मिन् यकारे परे तस्य परसवर्णः परस्य यकारस्य सवर्णः अत्र नासिकास्थानिकः अनुनासिकः यकारः भवति। स अनुस्वारस्थाने विधीयते। तेन संयन्ता एवं संपूर्वक वत्सर इति शब्दः तत्र मकारस्य अनुस्वारे अनुस्वारस्थाने अनुस्वारस्य सवर्णः इति सूत्रेण अनुनासिकस्य वकारस्य विधाने संवत्सरः एवं यम लोकम इति वाक्यम। यम लोकम, तो यम लोकम इति वाक्ये तत्र मकारस्य अनुस्वारे इत्यनेन अनुस्वारे सति अनुस्वारस्य यही परसवर्णः इति सूत्रेण अत्र परसवर्ण विधाने तत्र अनुनासिकस्य लकारस्य परसवर्णत्वेन विधानं भवति। तेन यन् लोकं तन् लोकम् इति तत्र स्वरूपं जायते। अत्र परसवर्णं यः भवति, तो परसवर्ण विधायकं यत् सूत्रं तद्वर्तते अनुस्वारस्य यही परसवर्णः इति सूत्रम्। तच्च सूत्रम् अष्टमाध्यायस्य चतुर्थपादस्य 58तमं सूत्रं वर्तते। अत्र द्वित्वविधायकम् अत्र सूत्रं भवति। अनचिच इति सूत्रम्। तच्च अष्टमाध्यायस्य चतुर्थपादस्य 47तमं सूत्रं वर्तते। तो पूर्वत्रा सिद्धम् इति सूत्रेण अत्र एतस्य असिद्धत्वं भविष्यति। यतोहि त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं स्यात् इति रीत्या पूर्वं शास्त्रम् अनचिच इति शास्त्रं, परशास्त्रम् अनुस्वारस्य परसवर्णः इति शास्त्रं तच्च असिद्धं भवति। तेन तस्य असिद्धत्वात् तत्र परस्य परसवर्णे एवं तत्र परसवर्णस्य असिद्धत्वात् अनुस्वारस्यैव दुर्वचनम्, अनुस्वारस्य दुर्वचनं भवति। तो अत्र संयन्तः संवत्सरः यल्लोकं तल्लोकं यत् रूपम् अत्र दर्शितं तत्र परसवर्णत्वं तदैव भवति यदा अण्त्वेन एतेषां यावालानां ग्रहणं जायते। यदा अण्त्वेन एतेषां ग्रहणं भवति तदा अननुनासिका यावला द्वयोः संज्ञाः भवन्ति। फलतः तत्र यकारसवर्णत्वेन वकारसवर्णत्वेन लकारसवर्णत्वेन अनुनासिकानां यवालानां ग्रहणात् अत्र परसवर्णः भवति इति ज्ञायते। तस्य च असिद्धत्वात्
अत्र द्विवचनं भवति अनुस्वारस्य इति भगवान् भाष्यकारः प्रतिपादयति। तत्र परस्य परसवर्णे कृते तस्य य ग्रहणेन ग्रहणात् पूर्वस्याय परसवर्णो यथा स्यात्। यतोहि तत्र यदा ते यावालाः तत्र अनुनासिकानुनासिक भेदयोः संज्ञकाः भवन्ति तदा तत्र परस्य परसवर्णे कृते य ग्रहणेन तेषां ग्रहणं भविष्यति। परस्य ग्रहणेन पूर्वस्याय परसवर्णः यथा स्यात्। पूर्वस्यापि अर्थात् पूर्वबाह्यः अनुस्वारः तस्य परसवर्णः यावाला रूपः स्यात्। एतदर्थं तत्र तादृशं ग्रहणं वर्तते। तदा उच्यते एतत् प्रयोजनं नास्ति, नैतदस्ति प्रयोजनं। वक्ष्यते द्विर्वचने परसवर्णत्वं सिद्धं वक्तव्यम्। दुर्वचनकर्तव्यतायां परसवर्णस्य असिद्धत्वं न भवति। तो कथम् असिद्धत्वं न भविष्यति? तत्र कारणं किं वर्तते? तत्र कारणमस्ति पूर्वत्रासिद्धीयमदित्वे इति तत्र परिभाषा वर्तते। अर्थात द्वित्वभिन्नस्थले एव पूर्वं प्रति परं शास्त्रम् असिद्धं भवति। यत्र द्वित्वकार्यं भवति तत्र पूर्वं प्रति परं शास्त्रम् असिद्धं न भवति इति पूर्वत्रासिद्धीयमदित्वे इति परिभाषायाः तात्पर्यं वर्तते। यतो हि यत्र द्विर्वचनस्य प्राप्तिर्भवति अनचिचो इति सूत्रेण, तर्हि द्विवचन विषयस्य अत्र सत्वात् द्विवचन विषयस्य अत्र सत्वात् परसवर्णस्य असिद्धत्वं न भविष्यति। यावता सिद्धम् उच्यते परसवर्णे एव तावत् भवति। अर्थात् परसवर्ण घटकः यः यावल तस्यैव द्वित्वादिकार्यं भविष्यति। एवं रूपेण अत्र आवश्यकता भवति तत्र परसवर्णे हि तर्हि कृते तस्य यर्ग्रहणेन ग्रहणार्थं द्विवचनं स्यात्। तो अत्र किं स्यात्? यर् इति प्रत्याहारेण तेषां परसवर्णानामपि यर्ग्रहणेन ग्रहणं भविष्यति। तत्र द्वित्वं कार्यं भविष्यति। तत्र उच्यते इह मा भूत् द्विर्वचनम्। अत्र द्विर्वचनस्य आवश्यकता का वर्तते? तत्र द्विर्वचनं कथं क्रियते? यथा अत्र वर्तते स्वरूपं संयन्तः संवत्सरः यन्लोकं तन्लोकम्। अत्र यकारस्य द्वित्वे सति यकारत्रयस्य श्रवणं प्रसज्येत, वकारत्रयस्य लकारत्रयस्य श्रवणं प्रसज्येत, अतएव द्वित्वं क्रियते। अतएव भाष्यकारः द्विर्वचनस्य प्रयोजनं वदति। ननु च भेदो भवति सति द्विर्वचने त्रियकारम् अस्ति द्विर्वचने द्वियकारम्। एवं अत्र कश्चन भेदः जायते। यदा द्विर्वचनं क्रियते यकारत्रयस्यापि श्रवणं भवति, अस्य द्विर्वचने केवलं द्वियकारस्य श्रवणं भवति। तदा उच्यते नास्ति भेदः। सत्यपि द्विर्वचने द्वियकारमेव भवति। तदा प्रश्नः भवति यदा द्विर्वचनं तदा त्रियकारः त्रयः यकारः तत्र भवन्ति, इत्थं तु प्रतीयते एव, कथं द्वियकारत्वमेव स्यात् तत्र इति प्रश्ने भाष्यकारः समादधाति। हलो यमां यमिलोपः इत्येवम् एकस्य लोपेन भवितव्यम्। तथा यकारत्रयं भवति तो हलः भवति प्रथमः यकारः, यत्र यकारत्रयं तत्र प्रथमद्वितीयस्य यकारस्य यमग्रहणेन ग्रहणं, तृतीयस्य यकारस्य यमि परत्वेन ग्रहणं भवति। एवं द्वितीयस्य यकारस्य लोपे सति यकारद्वयमेव श्रूयेत। अतः यदा कस्यचित् कार्यस्य विधानेन किमपि नूतनं स्वरूपं प्राप्यते तदा तस्य विधानस्य साफल्यं जायते, अन्यथा व्यर्थमेव तत् स्यात्। चेत् अत्र द्वित्वं क्रियते, हलो यमायं लोपः इत्यनेन लोपः क्रियते, तो सति द्वित्वेपि द्वियकारमेव स्यात्, यकारत्रयं न स्यात्, त्रियकारत्वं न स्यात् इति कृत्वा
अत्र द्वित्व विधानं व्यर्थमेव इत्युच्यते। तदा उच्यते एवमपि भेदः, अर्थात भेदः तु भवत्येव। कथं भेदः? सति द्विर्वचने कदाचित् द्वियकारं कदाचित् त्रियकारम् असति द्वियकारमेव। अर्थात यदा द्वित्वं क्रियते तदा कदाचित् अर्थात एकस्मिन् पक्षे द्वियकारस्य स्वरूपं प्राप्यते, द्वित्वपक्षे तु त्रियकारस्य स्वरूपं प्राप्यते। द्वित्वं न क्रियते चर्हि द्वियकारमेव तत्र स्वरूपं भवति। तदा उच्यते स एव कथं भेदो न स्यात्, अर्थात द्वियकारस्यैव स्वरूपं सर्वत्र कथं न भवेत्। तदा उच्यते यदि नित्यो लोपः स्यात्, यदि लोपः नित्यः स्यात् तदा केवलं द्वियकारस्यैव स्वरूपं द्वित्वे कृतेपि स्यात्, किन्तु एवं नास्ति। विभाषा स लोपः, हलो यमाम्यं लोपः इति सूत्रेण यः यकारस्य लोपः भवति स विकल्पेन भवति। विकल्पस्य सत्त्वात् तत्र कदाचित् द्वियकारः कदाचित् त्रियकारः एवं भेदः भवति इति कृत्वा अत्र अन्तस्थानाम् अत्र पाठः अणमध्ये वर्तते। येन संवत्सरः यल्लोकं तल्लोकं संयन्त इत्येवं भूताः ये प्रयोगाः तेषां व्युत्पत्तिः स्यात्, विवेचनं स्यात्, सिद्धिः स्यात्। भाष्यकारः वदति यथा अभेदः तथा अस्तु, अर्थात येन तत्र अभेदः भवेत्, अर्थात एकवाक्यता स्यात् तथा करणीया। अनेन किं ज्ञायते? अनेन ज्ञायते यत् अन्तस्थानां पाठः तत्र अणग्रहणेन ग्रहणार्थम् आवश्यकः एव। यथा भेदस्तु अनेन तत्र प्रतीयते। अधुना पुनः अपि विचारयति अनुवर्तते विभाषा शरोच यत् वारयत्ययं द्वित्वम्, अर्थात अनुस्वारस्य यही परसवर्णः नहीं हलो यमाम्यमि लोपः इति सूत्रे विभाषा ग्रहणस्य यह विचारः भवति। एवं झरोझरि सवर्णे इति सूत्रे हलो यमाम्यमि लोपः इति सूत्रे च यत् वैकल्पिकत्वस्य स्थितिः वर्तते, अर्थात विभाषा तत्र अनुवर्तते। अत्र अनुवर्तने प्रमाणं किं वर्तते, किमर्थं तत्र अनुवर्तनं क्रियते? तदा तत्र वार्तिककारः प्रतिपादयति अनुवर्तते विभाषा शरोच यत् वारयति द्वित्वम्। अत्र झरोझरि सवर्णे इति सूत्रे हलो यमाम्यमि लोपे इति सूत्रे विभाषायाः अनुवर्तनं यद्भवति तत्र प्रमाणं वर्तते यत् अनचिचा इत्यादि सूत्रैः यद्द्वित्वं भवति तस्य निषेधः शरोच इति सूत्रेण भवति। तो शरोच इति सूत्रं यद्द्विर्वचनस्य प्रतिषेधं शास्ति तद् ज्ञापयति आचार्यः यत् अत्र विभाषायाः अनुवृत्तिर्भवति। अत्र तात्पर्यं किम् एतस्य? अर्थात् तत्र यदा वैकल्पिकः लोपः भवति तदैव अत्र स्वरूपं सिद्ध्यति इति कृत्वा अत्र स्थितिर्भवति। अतएव तादृशः विचारः अत्र वर्तते। पुनः तत्र प्रश्नः भवति, भवान् कथयति यत्र शरोच यद्दुर्वचनं प्रतिशेषं तया शास्ति तद् ज्ञापयति आचार्यः इति विभाषा अनुवर्तते। तर्हि ज्ञापकस्य स्वरूपं किं, कथं ज्ञापयति, कथं कृत्वा ज्ञापकम् इति तत्र प्रश्नः। नित्ये हि लोपे प्रतिषेधार्थः न कश्चित् स्यात्।
यदि नित्यः लोपः स्यात् प्रतिषेध वचनम अनर्थकम स्यात्। कथम प्रतिषेध वचनम अनर्थकम स्यात्? नित्यः लोपः स्यात् चेत् तत्रुच्यते अस्त्वत्र द्विर्वचनम्। भवतु नाम अत्र द्वित्वं भवेत्। झरो झरि सवर्णे इत्यत्र लोपः भविष्यति। पश्यतु आचार्य विभाषा स्वलोपः अतो ततो द्विर्वचनं प्रतिषेधं शास्ति। अर्थात अत्र अयं यः लोपः वर्तते सः लोपः चेत् नित्यः स्यात् तर्हि नित्ये सति अत्र प्रतिषेध तत्र शरोच इति सूत्रेण यः प्रतिषेधः अत्र क्रियते सः प्रतिषेधः एव व्यर्थः स्यात्। अतः अत्र चेत् दुर्वचनं भवति तो झरोज सवर्णे तत्र लोपः भविष्यति तत्र तादृशः एव स्थितिः स्यात्। अतएव प्रतिषेधवचनम् अनर्थकं स्यात्। यतोहि तत्र लोपः नित्यः भवति, दुर्वचनं संजातं, दुर्वचने सति तत्र लोपोऽपि संजातः। तर्हि लोपे सति एक तत्र यथा अत्र कुत्रापि यत्र द्वित्ववचनं झरोझरि सूत्रस्य प्रवृत्ति यत्र वर्तते तो झरोझरि सवर्णे इत्यस्य यत्र प्रवृत्तिः वर्तते तत्र यदा द्वित्वं भवति द्वित्वस्य अनन्तरं लोपः जायते तर्हि तत्र द्वित्वाभावस्य यत् स्वरूपं तदेव तिष्ठति। तो शरोचि इति सूत्रेण निषेधेऽपि तद्रूपं भवति, शरोचि इति सूत्रेण अनिषेधेऽपि तादृशं स्वरूपं भवति। तदर्थम् अत्र विभाषा ग्रहण तत्र शरोचि इति निषेधः व्यर्थः स्यात्। अतएव अत्र विभाषा अनुवर्तते। यदा विभाषा अनुवर्तते तदा लोपः वैकल्पिकः। तेन यस्मिन् पक्षे तत्र लोपः न भविष्यति तस्मिन् पक्षे तत्र रूपद्वयस्य श्रवणं स्यात् तन्न भवेत् इति कृत्वा शरोचि इति सूत्रं तत्र निषेधाय प्रवर्तते इति तात्पर्यम्। तदा उच्यते नैतदस्ति ज्ञापकम्। एतद् ज्ञापकं नास्ति। कथं ज्ञापकं नास्ति? नित्येऽपि तस्य लोपे सप्रतिषेधः अवश्यं वक्तव्यः। अर्थात लोपः नित्योऽपि भवेत् चेत् तथापि सः प्रतिषेधः शरोचिति सूत्रेण द्वित्वस्य प्रतिषेधः अवश्यमेव करणीयः। यदेतत् अचोरहाभ्यां द्वे इति दुर्वचनम्। यतोहि अचोरहाभ्यां द्वे इति सूत्रं यद् वर्तते स लोपस्यापि अपवादः वर्तते। अतः तस्य निषेधाय शरोच इति सूत्रम् आवश्यकम् इति प्रतिपाद्यते। कथं? यर इत्युच्यते। अत्र यतोहि द्वित्वं कस्य भवति? अचः पराभ्यां रे फकाराभ्यां परस्य यरः द्वे स्तः इति सूत्रार्थः वर्तते। अत्र यर इति कथनं वर्तते? तो एतावन्तश्च यरः यत् यदुत झरो वा यमो वा। तो अत्र ये यरः सन्ति तत्र केचन झरि इति पदेन केषाञ्चित् ग्रहणं भवति, केषाञ्चित् यम इति पदेन ग्रहणं भवति। यदा झरि इति पदेन येषां ग्रहणं तो झरोझरि सवर्ण इत्यनेन लोपः। यम पदे तत्र यम प्रत्याहारत्वेन येषां ग्रहणं वर्तते तेषां हलो यमां यम इति सूत्रेण लोपः। तो यदि चात्र लोपः स्यात् द्विर्वचनम् अनर्थकं स्यात्। अत्र लोपः स्यात् तर्हि यद्वित्व विधानं वर्तते तत् अनर्थकं स्यात्। तर्हि तादृशलोपम् अपवादत्वेन प्रबाद्य अत्र अचोरहाभ्यां द्वे इति सूत्रेण द्वित्वं क्रियते इति तात्पर्यम्। तर्हि तत्रुच्यते किं तर्हि तयोः योगयोः उदाहरणं? तयोः योगयोः नाम झरोझरि सवर्णे हलो यमां यम लोपः। अनयोः योगयोः शास्त्रयोः सूत्रयोः किम् उदाहरणं स्यात्? यतोहि यत्र यत्र एतादृशम् उदाहरणं तत्र अचोराभ्यां द्वे इति सूत्रं तस्य प्रबाधकं स्यात्।
तदा उच्यते यद अकृते द्विर्वचने त्रिव्यंजन प्रयोगः, यत्र द्वित्वं तु न क्रियते तथापि व्यंजनत्रयस्य स्थितिः वर्तते, तत्र एतयोः प्रवृत्तिः भवति, एतत्स्वरूपं कुत्र वर्तते? तदा उदाहरणं दत्तं भगवता भाष्यकारेण, प्रत्तम अवत्तम आदित्यः, एतानि रूपाणि कथं सिद्ध्यन्ति तावत् विचारणीयम्। प्रपूर्वक दा धातुः वर्तते, अवपूर्वक दा धातुः वर्तते, तस्मात् दा धातोः अत्र ता प्रत्ययः, तो प्रदात अवदात इति स्थितिर्भवति। तस्याम् अवस्थायाम् अत्र किं जायते? अत्र यः दा घटकः आकारः वर्तते, तो अच उपसर्गात् तो इति सूत्रेण तस्य तकारः भवति। आ द त ता इति रूपं जायते। अधुना यः दकारः धातु घटकः तस्य चर्त्वेन तकारः भवति, तो एवं अकार तत्र तकारत्रयं, प्रथमः तकारः दकारस्थानिकः यः चर्त्वेन जातः, द्वितीयः तकारः यः अच उपसर्गतः इति सूत्रेण आकारस्य स्थाने संजातः, तृतीयः तकारः तः प्रत्ययस्य तकारः। एवं रूपेण प्रत्तम इत्यत्र अवत्तम इत्यत्र तकारत्रयं जायते। तो तकारत्रयस्य अत्र तकारत्रयं यद् वर्तते तद्द्वित्वं विनैव वर्तते। तो अत्र झरोझरि सवर्णे इत्यस्य सूत्रस्य प्रवृत्तिः भवति। तो झरः झरि परे, अत्र झर भवति, तत्र प्रथमः तकारः, झरि इत्यनेन द्वितीयस्य तकारस्य ग्रहणं भवति, तेन प्रथमस्य तकारस्य लोपे तकारद्वयस्य श्रवणं भवति, लोपाभावे तकारत्रयस्य एवं रूपं जायते। एवमेव आदित्यः इत्यत्र आदित्य शब्दात्, तो आदित्यस्य अपत्यादि इति विग्रहे दित्यादित्य प्रत्युत्तर पदाण्यः इति सूत्रेण यदा ण्यो प्रत्ययः क्रियते आदित्य शब्दात्, तदा आदित्ययो इति भवति। अत्र भवसंज्ञायां जातायां, यतो हि यकारे तद्धिते परेपि भवसंज्ञा भवति इति कृत्वा अत्र भवसंज्ञायां जातायाम् आदित्ययो इत्यवस्थायाम् अत्र यस्येति चैतन्येन यकार घटकस्य आकारस्य लोपे आदित्यो एवं रूपेण यकारद्वयस्य श्रवणं जायते। अत्र हलो यमामे लोपः इति सूत्रस्य प्रवृत्तौ सत्यां कदाचित् एकस्य यकारश्रवणं भवति, लोपाभावे यकारद्वयस्य श्रवणं जायते। एवं रूपेण हलो यमामे लोपः इत्यस्य उदाहरणम् आदित्यः इति भवति। प्रत्तम अवत्तम इति झरोझरि सवर्णे इत्यस्य उदाहरणं भवति। अत्र कश्चन न दोषः, अतः अनयोः योगयोः झरोझरि सवर्णे हलो यमाम्यं विलोपः इत्यनयोः नैरर्थक्यं न भवति। एवं भूतेषु उदाहरणेषु तेषां चारितार्थ्यात् इति भगवान् भाष्यकारः कथितवान्। पुनः तत्र कथयति य इदानीं कर्ता हर्ता इति दुर्वचन सामर्थ्यात् लोपो न भवति। अत्र यथा कर्ता क्री धातु ह्री धातु, अत्रापि त्रिच प्रत्ययः, प्रौल् त्रिचौ इति त्रिच प्रत्ययः भवति। ह्री त्रि क्री त्रि इति जायते। अत्रापि अर्धातु संज्ञा सार्धातु कर्तु इति सूत्रेण गुणादि रपरे कृते कर त्रि हर त्रि इति भवति। अचोरहाभ्यां द्वे इति सूत्रेण तकारस्य द्वित्वे कर्त्री हर्त्री इति जायते। स्वादिकारी कृते सति तत्र कर्ता हर्ता इति रूपं भवति। अत्र तकारद्वयं, तो अत्रापि झरोझरि सवर्ण इति सूत्रस्य अत्र प्रवृत्तिः भविष्यति, तेन एकस्य तकारस्य लोपः भविष्यति। तदा उच्यते कर्ता हर्ता इत्यत्र
दुर्वचन झरोझरिसवर्णी सूत्रस्य प्रवृत्तिर्न भवति। कथं? दुर्वचन सामर्थ्यात्, यतो हि दुर्वचनेनैव अत्र तकारद्वयम्। यदा अत्र लोपः स्यात् दुर्वचनश्रवणस्य अभावात् दुर्वचन विधानमेव व्यर्थं स्यात्। तदा कश्चन एवं वक्तुं शक्नोति यद् विधानं तु जातं, भवतु नाम लोपः, तेन किम्? तदा उच्यते येन सूत्रेण यत् कार्यं तस्य कार्यस्य स्वरूपं प्रयोगेऽपि श्रूयेत इति कश्चन नियमः। चेन्न श्रूयते तर्हि तस्य वैयर्थं भवत्येविति कृत्वा अत्र दुर्वचनस्य वैयर्थ्यापत्तिः स्यात्। अतएव अत्र द्विवचन सामर्थ्यात् झरोझरिसवर्ण इत्यनेन लोपः न भवति। तदा पुनः उच्यते एवं इहापि लोपो न स्यात् कर्षति वर्षति इति। यतो यत्रापि कृष विलेखने धातोः लट्लकारे शप् प्रत्यये गुणे रपरे कर्षति वर्षति वृषवर्षणे धातोः वर्षति इति रूपं भवति। अत्रापि अचौराभ्यां इति सूत्रेण षकारस्य द्वित्वे षकारस्य द्वयस्य श्रवणापत्तिः भवति। तत्र झरोझरिसवर्णे इत्यनेन लोपे सति एकस्यैव षकारस्य श्रवणं भवति, कर्षति वर्षति इत्यत्र उभयस्य श्रवणं न भवति। तस्मान् नित्येऽपि लोपे अवश्यं सप्रतिषेधः वक्तव्यः। तो अत्र द्वित्वस्य या प्राप्ति भवति तद्द्वित्वं न भवेत्। एतदर्थमेव शरोचि इति सूत्रस्य प्रतिषेधत्वेन ग्रहणं भवति। अत्र शर् परे षकारः, तत्र यर्त्वेन अत्र शरः भवति, शर् भवति। अस्मात् धेतोः अत्र अचः पराभ्यां रेफाहकाराभ्यां परस्य शरभूतस्य यरः अत्र ग्रहणं न भविष्यति। द्वित्वार्थं शरोचिति सूत्र निषेधात् तस्मान् नित्येऽपि लोपे अवश्यं सप्रतिषेधः वक्तव्यः इत्युच्यते। तदेतत् अत्यन्त संदिग्धम् आचार्याणां वर्ते विभाषानु तदेतत् अत्यन्त संदिग्धम् आचार्याणां वर्तते विभाषानुवर्तते न वा। अत्र पुनः अपि एकः प्रश्नः अत्र उपस्थापितः उपसंहारत्वेन। अत्र तत्र यः विभाषानुवर्तते इति कथनं वर्तते वार्तिककारस्य अनुवर्तते विभाषा सरोचिवार्यत्ययं द्वित्वम्। तो अत्र विभाषायाः अनुवर्तनम् अत्र कृतं वर्तते, तत् संदिग्धं वर्तते। यतो हि त्रिव्यञ्जन संयोग श्रवणात्, अतः अणुदित् सूत्रणकारेण यः प्रत्याहारः कृतः तस्य तत्र अणत्वेनैव ग्रहणं करणीयम्। णकारेणैव स प्रत्याहारः ग्राह्यः, चकारेण स प्रत्याहारः न ग्राह्यः, अन्यथा एतस्य स्वरूपस्य तत्र स्थितिः न स्यात्। एवं रूपेण कश्चन विचारः अत्र भगवता भाष्यकारेण प्रदत्तः, येन ज्ञायते तत्र अणदिसूत्रे पर्णकारेणैव तत्र अणग्रहणं भवति। चकार ग्रहणं चेत् तत्र क्रियते, अजुदित् सवर्णश्च प्रत्ययः क्रियते, तर्हि संयन्तः संवत्सरः एवं भूताः ये प्रयोगाः तेषां सिद्धिर्न भविष्यति। एवं रूपेण भगवता भाष्यकारेण अत्र प्रतिपादितम्। अधुना तत्र एकम् अपरं सूत्रं वर्तते, लण् इति सूत्रं। तत्रापि विचारः करणीयः। यद्यपि लण् इति सूत्र विषये अपरोपि कश्चन विचारः स्यात्, लकार ग्रहणस्य का आवश्यकता, लकारस्य किं वा प्रयोजनम् इति विषयेपि काचन चर्चा करणीया भवेत्। किन्तु सा चर्चा तत्र हैवरिड् सूत्रे एव विहिता। अस्मिन्नेव प्रसंगे यस्य व्याख्यानम् अधुना विहितं
किमर्थम अंतस्थानाम अणसूपदेशः क्रियते एवं रूपेण सा शंका विहिता। यतो हि तत्र समेषाम् अंतस्थानां कृते विचारः भवति, तर्हि सोऽपि विचारः अत्र कृतः वर्तते। यद्यपि अणुसूत्र विषये अयं कश्चन विचारः सञ्जातः इस्मिन् प्रसंगे, तर्हि तत्र एतस्मिन् विषये अणुसूत्र विषये तत्र भूयः विचार विधानस्य आवश्यकता नास्ति। तथापि क्वचित् प्रसंगेन या प्रसंगवशात् भाष्यकारः पुनरपि तस्य विषये व्याख्यानं कदाचित् विददाति। एवं सर्वत्र न, किन्तु कदाचित् प्रसंगात् पुनरपि तथा कथनं क्रियते भगवता भाष्यकारेण। लण्वसूत्रे यः विचारः वर्तते सः केवलं णकारम् अनुबन्धम् आदाय, यत् अयं यः णकारः अनुबन्धत्वेन लणिसूत्रे गृहीतः वर्तते तस्य किं प्रयोजनं। सर्वत्र ये णकार घटकाः अण् प्रत्ययाः सन्ति येषां सूत्रेषु ग्रहणं वर्तते, तेषु सूत्रेषु यः अण् प्रत्याहारः सः पूर्वणकारेण भवेत् परणकारेण वा भवेत् इत्यपि विचारः आवश्यकः। चेत् सर्वत्र परेण णकारेण गृह्यते तत्र कः दोषः, को वा लाभः। एवं पूर्वेण णकारेण गृह्यते तत्र का हानिः, को वा लाभः इति विषये कश्चन विचारः करणीयः स्यात्। यद्यपि अणुसूत्रेपि अयं विचारः भवितुमर्हेत्, किन्तु तत्र प्रणकारस्य विचारः नैव कृतः इति कृत्वा पर्णकारे लणसूत्रे इत्यत्रैव विचारः भवति। अतः भगवान् भाष्यकारः अत्र कथयति, अयं णकारो द्विरनुबध्यते पूर्वश्चैव परश्च तत् अत्र ग्रहणेषु इण् ग्रहणेषु च संदेहो भवति पूर्वेण वा स्युः परेण वा। अत्र णकारस्य यतो हि सर्वेपि अनुबन्धाः सकृद्विदिष्टाः, अयं णकारः तत्र स्थलद्वये उपदिष्टः अनुबन्धत्वेन, अयम् इत्यत्र लण् इत्यत्र। तर्हि सर्वत्र अयं सन्देहः भवति पूर्वेण तत्र अण् ग्रहणेषु अर्थात् अण् ग्रहणेषु अण् यत् यस्मिन् सूत्रे अण् इत्यस्य कथनं वर्तते तेन अण् ग्रहणेषु अण्ग्राहकेषु सूत्रेषु एवं रूपेण अण्घटितेषु सूत्रेषु, अण्ग्राहकेषु अण्घटितेषु सूत्रेषु तत्र संदेहः भवति। यत्र णकार तत्र अण् प्रत्याहारः पूर्वणकारेण सिद्धः भवति, परणकारेण वा सिद्धः भवति एवं रूपेण। एवं इण् ग्रहणे यत्र यत्रापि इण् ग्रहणं वर्तते, पूर्वेणकारेण अत्र इण् प्रत्याहारस्य ग्रहणं वर्तते, परेणकारेण वा इण् प्रत्याहारस्य ग्रहणम् एवं कश्चन सन्देहः भवति पूर्वेण वा स्युः परेण वा स्युः। अत्र तस्य सन्देहस्य निराकरणं कथं भवेत् इति कृत्वा अयं विचारः प्रवर्तते। तत्र उच्यते कथमस्मिन् तावत् अण् ग्रहणे सन्देहः, अर्थात् प्रथमे अण् ग्रहणे सन्देहः, द्वितीये वा अण् ग्रहणे सन्देहः। कथमस्मिन् अतएव लिखनीयम्, यद्यपि अत्र कथमस्मिन् इति न लेखनीयं, कतरस्मिन् इति लेखनीयम्। यतो हि यत्र उभयोः एकस्य निर्धारणं तत्र डतर प्रत्ययः भवति, बहुषु यदा एकस्य निर्धारणं तदा तत्र डतं प्रत्ययः भवति। अत्र कतरस्मिन् इति पाठे कथमस्मिन् इति पाठः कथं वर्तते, तदा अत्र एतस्मिन् विषये उद्योतकारः अत्र किञ्चित् समाहितवान्। किं समाहितं तेन,
कतरस्मिन् इति पाठेपि डतरादि विधौ उपाधि प्रत्याख्यानात् न दोष इति बोध्यम्। तो तत्र कतरस्मिन् इति पाठः, कथमस्मिन् इति पाठः। अत्र वस्तुतः कथमस्मिन् इति पाठः एव शोभनः। कथं? कथमस्मिंस्तावत् अणग्रहणे, यतो हि यानि सूत्राणि यत्र अणग्रहणं वर्तते तानि बहूनि सन्ति। अत्र णकार कथम इत्यनेन णकारस्य तथा लणघटकस्य णकारस्य अयुणघटकस्य णकारस्य ग्रहणं नास्ति, अपितु येषु सूत्रेषु अणग्रहणं वर्तते तेषां तत्र ग्रहणमस्ति। तो कथमस्मिन् अणग्रहणे अर्थात कथमस्मिन् अर्थात येषु सूत्रेषु अणग्रहणं वर्तते तेषु सूत्रेषु कस्मिन् सूत्रे अणग्रहणे अयं संदेहः भवति यत् एतस्मिन् सूत्रे यः अणप्रत्याहारः सः पर्णकारेण गृहीतव्यः पूर्णकारेण गृहीतव्यः इति एवं मनसि निधायैव कथमस्मिन् इति प्रश्नः। कतरस्मिन् इति कश्चन चेत् पाठः, तदा तथा तत्रापि अर्थः भवितुम् अर्हति यत्र अत्र अण पूर्वेण नकारेण गृहीतः यः अणप्रत्ययः तस्मिन् विषये प्रश्नः, आहोस्वित लण घटकेन नकारेण विहितः यः प्रत्याहारः तस्मिन् विषये तत्र संदेहे एवं रूपेण कश्चन तत्र विचारः प्रवर्तेते। अतएव यह पाठः अत्र स्वीकृतः कथमस्मिन् तावत् अणग्रहणे संदेहः सः पाठः शोभनः। कथमस्मिन् अर्थात् ये सूत्रेषु अणग्रहणं वर्तते तेषु अणग्रहणेषु सूत्रेषु कथमस्मिन् अणग्रहणे सूत्रे अयं संदेहः प्रवर्तते इति एवं रूपेण तत्र एतस्याः पङ्क्तेः अर्थः कर्तुं शक्यते। तत्र प्रथमं सूत्रं भाष्यकारः प्रदर्शयति भ्रेलोपे पूर्वस्य दीर्घोणः। अत्र संदेहः स्यात्, पूर्वेण तत्र णकारेण अत्र अणग्रहणं वर्तते, परेण वा णकारेण अत्र ग्रहणं वर्तते। तत्र भगवान् भाष्यकारः वार्तिककारः कात्यायनश्च तत्र प्रतिपादयतः असन्दिग्धम्, अर्थात् तत्र संदेहः एव नास्ति, पूर्वेणैव अत्र ग्रहणं वर्तते परेण न वर्तते। तदा प्रश्नः भवति कुत एतत्, कथं ज्ञायते यत् पूर्वेणैव अणग्रहणं वर्तते परेण नास्ति, किमत्र प्रमाणं वा, कश्च हेतुः इति प्रश्नः भवति। भाष्यकारः कथयति पराभावात् न हि ढ्रलोपे परेणः सन्ति, अर्थात यत्र ढकारस्य लोपः रेफस्य लोपः वर्तते तस्मिन् लोपे परे तत्र अणः न सन्ति। अणः न सन्ति तस्य किं तात्पर्यम्, अर्थात यदा परेणकारेण तत्र अणत्वेन ग्रहणं कस्यचित् क्रियते तदा अ इ इति व्यतिरिक्ततया ये ऋकारः लृकारः एकारः ओकारः इकारः उकारः ते कुत्रापि प्रयोगे सन्त्येव नहीं। अतएव तस्य तत्र परेणकारेण अणग्रहणस्य वैयर्थ्यं स्वतः स्यात् इति कृत्वा पूर्वेणैव णकारेण अणग्रहणं क्रियते, परेणकारेण तत्र अणग्रहणं न क्रियते इति समाहितवान् भाष्यकारः। किन्तु तदा उच्यते एवं नास्ति, कुत्रापि प्राप्यते इति। ननु चायमस्ति आत्रिढः आवृढः, अत्र त्रिह धातु व्रीह धातु वर्तते, तस्मात् क्ता प्रत्ययः त्रिहता व्रीहत इति भवति। अत्र त्रिहता व्रीहत क्ता प्रत्ययस्य इत्यवस्थायाम् अत्र होढः इति ढकारः, अत्र उभयत्र ढकारे सति आत्रिढता आवृढत इति स्यात्। अनन्तरं तत्र
झषस्तथोर्धोर्धा इति सूत्रेण तकारस्य स्थाने अत्र थकारः भविष्यति, जस्त्वेन ढकारः भविष्यति। तेन आ त्रिढ ढा आ बृढ ढ इत्यवस्थायां ढोढे लोपः हि सूत्रेण पूर्वस्य ढकारस्य लोपः भवति। तेन आ त्रिढः आ बृढः इति रूपं जायते। अत्र परेण णकारेण चेत् अण् गृह्यते तदा अत्र ढलोपनिमित्तके ढे इति परे ढ इति परे यः पूर्वः अण् त्रिघटकः व्रीघटकः ऋकारः तस्य स्थाने ढलोपूर्वस्य दीर्घोण इति सूत्रेण दीर्घे कृते आत्रीढः आव्रीढः इति रूपं स्यात्। तो एवं भवितुमर्हति। तदा उच्यते एवं तर्हि सामर्थ्यात् पूर्वेण न परेण। तदा उच्यते अनयोः प्रयोगयोः सतोः अपि अत्र यत् अण्ग्रहणमेतस्मिन् सूत्रे क्रियते तेन ज्ञायते अत्पूर्वेणैव णकारेण अत्र ग्रहणं वर्तते, परेण णकारेण न वर्तते। यदि हि परेण स्यात् अण्ग्रहणम् अनर्थकं स्यात्। अत्र अण्ग्रहणम् अनर्थकं कथं स्यात्? यतो हि तत्र अण् प्रत्याहारे रि लृ ए ओ ऐ औ ह य व र ल एतेषामपि ग्रहणं स्यात्। एतेषां किमपि प्रयोजनं तत्र नास्ति। तत्र अचित्येव ब्रूयात्। अर्थात् ढलोपे पूर्वस्य दीर्घो च इत्येवं सूत्रं कुर्यात् अथवा एतदपि न कुर्यात्। एतस्यापि आवश्यकता नास्ति। कथम् आवश्यकता नास्ति? यतो हि यद् दीर्घकार्यं भवति तत्तु अचः एव भवति। तो अग्रहणेऽपि अचि अत्र दीर्घकार्यं स्यादेव। पुनः अण्ग्रहणस्य क्या आवश्यकता? परन्तु सूत्रे अण्ग्रहणं कृतं वर्तते। ढलोपूर्वस्य दीर्घोणः इत्येवं रूपम् अनेन ज्ञायते। अत्र अण्ग्रहणसामर्थ्यात् अत्र पूर्वेणैव णकारेण तत्र अण्ग्रहणं क्रियते, न तु परेणकारेण। अतएव अचः ग्रहणमपि अत्र न वर्तते। फलतः अत्र अत्र आत्रिढः आवृढः इत्यत्र दीर्घः न सिद्ध्यति ऋकारस्य अण्त्वाभावात्। एवं रूपेण भाष्यकारेण समाहितम्। तर्हि उच्यते अस्मिंस्तर्हि अण्ग्रहणे सन्देहः केन? ककार प्रत्यये परे पूर्वस्य अणः ह्रस्वः भवति। अत्र केण इत्यत्र यत् अण्ग्रहणं वर्तते तत्र पूर्वेणकारेण अत्र अण् प्रत्याहारः परेणकारेण वा इति कश्चन सन्देहः जायते। भाष्यकारः तत्र वदति असन्दिग्धं पूर्वेण न परेण। अत्रापि असन्दिग्धं वर्तते। पूर्वेणैव णकारेण अत्र अण् प्रत्याहारः परेणकारेण। कुत एतत्? कथमित्थं स्वीक्रियते? पराभावात्। अर्थात् तत्र ककारे परे तत्र न केऽपि अणः एवं भूताः सन्ति यत्र ह्रस्वकार्यं स्यात्। तो एवं अतः भगवान का भाष्यकारः कथयति न पराभावात् न हि के परे अणः सन्ति। के नाम क प्रत्यये परे ककारादि प्रत्यये परे तत्र एवं भूताः अणः न सन्ति यत्र ह्रस्वकार्यं स्यात्। तदा तत्र प्रयोगौ प्रदर्शयति भाष्यकारः। ननु चायमस्ति नौ गोका नौका। तो गोका नौका इत्यत्र गौरेव गौका नौरेव नौका यावदिभ्य इत्यादि सूत्रेण अत्र कन् प्रत्यय कृते सति स्वार्थे अत्र गोका नौका इति रूपं भवति। अत्र क प्रत्ययः वर्तते। गो शब्दः तत्र पुल्लिङ्गोऽपि वर्तते स्त्रीलिङ्गोऽपि वर्तते। अतः अयं गौः इयं गौः। यदा गो शब्दः वृषभस्य वाचकः भवति तदा पुल्लिङ्गः भवति।
यदा गो शब्दः तत्र धेनुवाचकः भवति तदा स्त्रीलिङ्गः भवति। अत एव अत्र गोका इति रूपं वर्तते। गो शब्दात् कन् प्रत्यये गोरेव गौरेव गोका नौरेव नौका। अत्र क प्रत्यय कृते सति स्त्रीत्व विवक्षायां टापि सति गोका नौका इति भवति। अत्र केण इति सूत्रेण ह्रस्वस्य प्राप्ति भवेत्। तेन गुका नुका इति रूपं स्यात् ह्रस्व कृते सति। तो अत्र कथं न प्रवर्तते? एतत् उदाहरणं भवितुमर्हति केण इति सूत्रस्य। यदा परेण कारेण तत्र स्वीक्रियते तदा उच्यते एवं तर्हि सामर्थ्यात् परेण न पूर्वेण। अत्रापि अणग्रहणं यत् कृतं वर्तते तेन अत्र ज्ञायते यत्र अणग्रह सामर्थ्यात् अत्र यः अणप्रत्याहारः स पूर्वेण गृहीतः वर्तते न तु परेण। यदि हि परेण स्यात् अणग्रहणवर्तकं स्यात् केचः इत्येव ब्रूयात् अथवा एतदपि न ब्रूयात् अचो ह्येतत् भवति ह्रस्वो दीर्घः प्लुतः। अर्थात अत्र एतस्य अत्र अणग्रहणं भगवता तत्र सूत्रकारेण कृतं। तत्र अणग्रहण सामर्थ्यात् एतत् ज्ञायते यत् पूर्वेणैव अणप्रत्याहारः स्वीकरणीयः न तु परेण कारेण। अन्यथा केण इत्यस्य स्थाने केचः इत्येव कथयेत् अथवा अत्र अच् कथनस्यापि आवश्यकता न वर्तते, केवलं के इति कथयेत्। ह्रस्वः इत्यस्य अनुवृत्तिरत्र जायते। के प्रत्यये परे पूर्वस्य ह्रस्वः भवति। तो पूर्वः कः? यः अच्। यतो हि ह्रस्व इति संज्ञा दीर्घ इति संज्ञा प्लुत इति संज्ञा अचां भवति। अतः अचः स्थाने ह्रस्व भविष्यति, कस्यचित् हलः स्थाने न भविष्यति। तो अकृतेपि अज्ग्रहणे तत्र ह्रस्व विधानं स्यात्। तथापि यत् अणग्रहणं भगवता सूत्रकारेण कृतं तेन ज्ञायते अत्र पूर्वेणैव णकारेण अणग्रहणं वर्तते, परेण कारेण अणग्रहणं न वर्तते। एतत् समाधानं कृतं वर्तते। अग्रे तत्र उच्यते तत्र असंदिग्धं पूर्वेण कारेण कुत एतत् पराभावात् नहि पदान्तः परे अणः सन्ति एवं रूपेण अत्र तथैव समाहितं। ननु चायमस्ति कर्तृ हर्तृ इति। अत्र कर्तृहर्ति इत्यत्र इति विषये एतत् कथनं कथं वर्तते? वस्तुतः अणोप्रगृह्यानुनासिके एतस्य विषये प्रश्नः वर्तते। अणोप्रगृह्यानुनासिके इत्यत्र यत्र अणग्रहणं तत्र पूर्वेण भवेत् परेण वा भवेत् इति प्रश्नः अत्र जायते। तो तत्र उदाहरणं दत्तं कर्तृहर्ति। तो कर्तृहर्ति अत्र अणग्रहणं यद् वर्तते तेन अत्र त्रि इत्यस्य हर्तृघटकस्य त्रि ऋकारस्य कर्तृघटकस्य ऋकारस्य अत्र अनुनासिकत्वं न भवति, अन्यथा त्रापि अनुनासिकत्वं स्यात्। तो अनेन ज्ञायते यत् पूर्वेणैव भवति परेण न भवति। एवं तर्हि सामर्थ्यात् पूर्वेण न परेण। यदि परेण स्यात् अणग्रहणम् अनर्थकं स्यात् अचो प्रगृह्यानुनासिको इत्येव ब्रूयात्। किन्तु इत्थं न कृतं वर्तते। अनेन ज्ञायते अणोप्रज्ञानुनासिका इति सूत्रेपि यत् अणग्रहणं वर्तते तत् परेण कारेणैव तस्य स्वरूपं ज्ञायते। पूर्वेणैव अणकारेण तस्य स्वरूपं ज्ञायते, परेण कारेण न भवति। अथवा तस्यापि अचः इति कथनस्यापि आवश्यकता नास्ति, यतो हि प्रगृह्य संज्ञा या भवति स अचः एव भवति, अन्यस्य न भवति इति कृत्वा तत्रापि
अणग्रहणस्य अच इति कथनस्यापि आवश्यकता नास्ति। तथापि यत् अणग्रहणं वर्तते अणग्रहणसामर्थ्यात् पूर्वेणैव तत्र अणप्रत्याहारः स्वीकरणीयः न परेण इति समाधानं कृतवान् भगवान् भाष्यकारः। तर्हि एकम् अपरमपि सूत्रं वर्तते यत्र अणग्रहणं वर्तते तत्र कुत्र अणग्रहणं परेण वा पूर्वेण वा किञ्च तत्सूत्रं उरणरपरः इति सूत्रम्। अस्मिंस्तर्हि अणग्रहणे सन्देहः उरणरपरः इति भाष्यकारः प्रतिपादयति। असन्दिग्धं पूर्वेण न परेण कुत एतत् पराभावात् नैव स्थाने परेण सन्। तात्पर्यं किमस्ति? अत्रापि पूर्वेणैव अणग्रहणं वर्तते परेण नास्ति यतो हि पराभावात्। अर्थात् यत् उरणरपरः ऋकारस्य स्थाने विधीयमानः यः अण् सः अण् कथं भूतः भवति? अकाररूपः, इकाररूपः, उकाररूपः। ऋकाररूपः, लृकाररूपः, एकाररूपः, ओकाररूपः, ऐकाररूपः, औकाररूपः कुत्रापि न प्राप्यते। अतएव भगवान भाष्यकार न हि उह स्थाने परे अणः सन्ति अर्थात अणः विधानं न भवति। ननु चायमस्ति कर्तृर्थम हर्तृर्थम अर्थात कर्तृ अर्थ हर्तृ अर्थ। अत्र ऋकारस्य स्थाने यण रेफः प्रवर्तते। यदा परेणकारेण अण् प्रत्याहारः गृह्यते तत्र यः रेफः तस्यापि अण् प्रत्याहारे ग्रहणं स्यात्। तो कर्तृर्थम इत्यत्र हर्तृर्थम इत्यत्र यः रेफः सः अण् वर्तते। तो अयं प्रयोगः उदाहरणत्वेन दातुं शक्यते। तदा प्रश्नः भवतु नाम एतस्य ग्रहणम् अस्माभिः क्रियते परेणैव णकारस्य, किन्तु कथयतु तत्र रेफस्य विधानं यत् जायते ऋकारस्य स्थाने यणत्वेन तत्र उरणरपरः इति सूत्रं किं कुर्यात्? तत्र गत्वा उच्यते तत्रापि रेफं कुर्यात्। रेफद्वयस्य श्रवणं तत्र प्रसज्येत। किञ्च स्यात् यदत्र रपरत्वं स्यात् द्वयोरुभयोः श्रवणं प्रसज्येत। रेफद्वयस्य श्रवणं तत्र भविष्यति। भाष्यकारः कथे नहीं तत्रापि रेफद्वयस्य श्रवणं न भविष्यति। कथं? हलो यमाम्य लोपः इति सूत्रेण एकस्य रेफस्य तत्र लोपः स्यात्। लोपः यदा स्यात् तर्हि एकस्यैव रेफस्य श्रवणं स्यात्। तो कृतेपि रपरत्वे एकस्यैव रेफस्य श्रवणम् अकृतेपि रेफे तत्र एकस्यैव रेफस्य श्रवणं फलतः अत्र उरणरपरः इति रेफ विधानमेव व्यर्थं स्यात् प्रयोगे तस्य स्वरूपस्य अदर्शनात्। तदा उच्यते एवं नास्ति। हलो एवम् इति सूत्रेण यः लोपः सः विकल्पेन भवति। यदा लोपः न भविष्यति तदा रकारद्वयस्य श्रवणं, यदा लोपः भविष्यति तदा एकस्य रेफस्य श्रवणं। तर्हि रेफद्वयस्य श्रवणं स्यात्। एतदर्थम् अत्र परेणकारेण तत्र अण् प्रत्याहारः गृह्णीयः। तदा उच्यते विभाषासु लोपविभाषण अयं तर्हि नित्यः लोपः रोरि। तदा उच्यते भवतु नाम हलो इमामि इति सूत्रेण यः लोपः सः विभाषा भवति, किन्तु अपरमपि लोप विधायकमेकं सूत्रं वर्तते। किञ्च तत्सूत्रं रोरि इति सूत्रं। रेफे परे रेफस्य लोपः स्यात्। अत्र रेफे परे प्रथमस्य रेफस्य लोपः भविष्यति। तेन अत्रापि एकस्यैव लोपस्य श्रवणं प्रसज्यात्। तदा उच्यते पदान्तस्य इत्येव सः। स लोपः यः भवति वो पदान्तस्यैव भवति इत्येव सः इत्युच्यते। तदा उच्यते न शक्यः स पदान्तस्य इत्येव विज्ञातुम्।
सः पदान्तस्यैव रोरि इति सूत्रेण रेफस्य रेफे परिलोपः भवति इति न वक्तुं शक्यते, यतो हि अन्यत्र अपदान्त विषयेऽपि तस्य लोपः भवति। यही लोपः न स्यात् चेत् पदान्तस्य लोपः इत्युच्यते, तर्हि अत्र अजर्घाः इत्यत्र यः रेफस्य लोपः भवति स न भवेत्। अजर्घा इत्यस्य सिद्धिः कथं भवति? तत्र लोपस्य रेफ रोरि इति सूत्रस्य प्राप्तिर्कथं भवति? कया रीत्या एतस्य प्रसङ्गस्य समाधानं भवितुमर्हति? एतद्विषये श्वः कथयितास्मि। तत्र एतस्य विषये विचारः तत्र श्वः तत्र भविता। समयस्य अत्र सत्त्वात् अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।